नमस्काराः सुहृदः। अद्य तिङन्तप्रकरणे भुवादौ पञ्चमः पाठः अस्माभिः आरभ्यते। यः युष्मद्युपपदे समानाधिकरणे स्थानिन्यपि मध्यमः इत्येतावत्पर्यन्तं केषाञ्चित् सूत्राणां व्याख्या विहिता। ततः अग्रे अद्य प्रहासे च मन्योपपदे मन्यतेरुत्तम एकवच्च इत्यारभ्य व्याख्यायते। अस्मिन् सूत्रे प्रहासे इति सप्तम्येकवचनान्तं च इति अव्ययं मन्योपपदे इति समस्तं सप्तम्येकवचनान्तं मन्यतेः पंचम्येकवचनान्तम् उत्तमः प्रथमैकवचनान्तम् एकवत् च इति द्वे पदे अव्यये। अत्र वाक्यद्वयं विधातव्यम्। प्रथमं प्रहासे च मन्योपपदे इति एकं वाक्यं। परिशिष्टं द्वितीयं वाक्यं मन्यतेः उत्तमः एकवच्च इति द्वितीयं वाक्यं। प्रथमस्य वाक्यस्य अर्थो विधेयः। प्रहासे च मन्योपपदे इत्यस्य अर्थो विधीयते। मन्योपपदे इत्यस्मिन् पदे सप्तम्यन्ते बहुव्रीहिः समासः अस्ति। तस्य विग्रहः अस्ति मन्यः उपपदं यस्य। अन्य पदार्थतया धातोः इत्युपस्थितो भवति। मन्य धातुः उपपदं यस्य धातोः सः मन्योपपदः तस्मिन् मन्योपपदे इत्येवं विग्रहो जायते। मन्य इति शब्देन शन विकरणः मन धातुः गृह्यते, न तु उ विकरणः। मन धातुः उ विकरणोऽपि अस्ति, तनादौ भवति उ विकरणः। तनादिक्रियभ्यः उः यस्य मनुते इति रूपं भवति। अत्र तस्य व्यावर्तनाय शन विकरण निर्देशः कृतः। मन्य इत्यत्र यः य शब्दः सः शन विकरणस्य वर्तते। मन्य इत्यस्य अर्थः शन विकरणः अर्थात् दिवादिगणीयः मन धातुः। स धातुः उपपदं यस्य प्रकृतिभूतस्य धातोः सः प्रकृतिभूतः धातुः मन्योपपदः तस्मिन्। अतएव व्याख्यातं ग्रंथकृता मन्य धातुः उपपदं यस्य धातोः तस्मिन् प्रकृतिभूते सति। अयम् अर्थः मन्योपपदे इति शब्दस्य वर्तते। मध्यमः स्यात्। मध्यमः इति पदम् अनुवर्तते पूर्वसूत्रात् युष्मद्युपपदे समानाधिकरणे स्थानिन्यपि मध्यमः। अस्मात् सूत्रात् मध्यमः इति पदस्य अनुवृत्तिः अस्ति। अतः अर्थः संजातः मध्यमः स्यात्। कदा स्यात्?
परिहासे गम्यमाने। प्रहासे इत्यस्य अर्थः परिहासे। यदा वाक्येन मित्राणां मध्ये परस्परम् अन्योन्यस्य परिहासो भवति। मित्राणि अन्योन्यस्य परिहसन्ति मनोविनोदार्थं। यदा परिहासः गम्यते वाक्येन तदा किं भवति? अस्मद्युत्तमः इति अग्रिमेण सूत्रेण प्राप्तस्य उत्तमपुरुषस्य स्थाने अनेन सूत्रेण मध्यमपुरुषादेशो भवति। अयम् अपवादः। अस्मद्युत्तमः इति सूत्रेण प्राप्तस्य उत्तमपुरुषस्य अपवादः अयम्। प्रथमेन वाक्येन उत्तम पुरुषं बाधित्वा मध्यम पुरुषो भवति। तो प्रथमस्य वाक्यस्य अर्थः अवगतः। मन्य धातुः पदं यस्य धातोः तस्मिन् प्रकृतिभूते धातौ शति धातोर्विहितस्य लस्य स्थाने उत्तम पुरुषस्य स्थाने अश्मदि अप्रयुज्यमाने अपि तदर्थे गम्यमाने उत्तम पुरुषस्य स्थाने तदपवादः मध्यम पुरुषादेशो भवति। द्वितीयं वाक्यं वर्तते मन्यते उत्तमः एकवचः। मन्यते अर्थात शन विकरण मन धातोः विहितस्य लस्य स्थाने उत्तमः भवति। अयम् उत्तमः मध्यम पुरुषापवादः। पूर्वसूत्रेण युष्मद्युपपदे समानाधिकरणे स्थानिन्यपि मध्यमः इति सूत्रेण प्राप्तः मध्यम पुरुषः तं बाधित्वा अपवादत्वात् अनेन सूत्रेण उत्तम पुरुषो विधीयते। मन्यतेस्तु उत्तमः स्यात्। मन धातोः विहितस्य लस्य स्थाने उत्तमः आदेशो भवति। मन धातुः शन विकरणः उपपदं यस्य धातोः तस्य प्रकृतिभूतस्य धातोः तस्मात् प्रकृतिभूतात् धातोः विहितस्य लस्य स्थाने मध्यम पुरुषो भवति उत्तम पुरुषं बाधित्वा। पूर्वसूत्रेण प्राप्तस्यापि अयम् अपवादः अग्रिम सूत्रेण प्राप्तस्यापि अयम् अपवादः। पूर्वसूत्रेण प्राप्तस्य मध्यमस्य स्थाने मन धातोः उत्तम पुरुषो भवति अनेन सूत्रेण द्वितीयेन वाक्येन। अग्रिमेण सूत्रेण अस्मदि अप्रयुज्यमानेपि प्राप्तस्य उत्तम पुरुषस्य अपवादः प्रथम वाक्येन विधीयमानः मध्यम पुरुषः अस्ति। उदाहरणेन स्पष्टी भविष्यति। शंके यत् सूत्रस्य अर्थकरणेन भवतां बुद्धौ अर्थः पूर्णतया स्पष्टः न संजातः स्यात्, परन्तु यदा अस्य सूत्रस्य उदाहरणं प्रदास्यते तदा अर्थः विशेषतया स्पष्टः भविष्यति। यदि वाञ्छा तर्हि अत्रैव उदाहरणं प्रदेयम् अर्थस्य स्पष्टीकरणाय। उदाहरणम् अग्रे प्रदत्तम् अस्ति, तत् उदाहरणम् अत्रैव प्रदर्शयामि। एहि मन्ये ओदनं भोक्ष्यसे इति भुक्तः सः अतिथिभिः। इदम् एकम् उदाहरणम् अस्ति। एवमेव द्वितीयं तृतीयम् अपि उदाहरणं प्रदर्शितं वर्तते। एहि मन्ये ओदनं भोक्ष्यसे इति भुक्तः सः अतिथिभिः। अयं परिहासः वर्तते। यदा
कश्चन सुहृद दूरतः बुभुक्षितः सन् गृहम् आयाति तस्य बुभुक्षा वर्तते तदा अन्येन मित्रेण परिहस्यते हे हि मन्ये ओदनं भुक्ष्यसे ओदनस्तु नास्ति कुतः अतिथिभिः सर्वः ओदनः भुक्तः इदानीं किं करिष्यसि अयं परिहासः वस्तु कथनं नास्ति गृहे ओदनः नास्ति इति न अतिथिभिः सर्वः ओदनः भुक्तः इति न परिहस्यते मनोविनोदः क्रियते अत्र मनधातोः मध्यम पुरुषः प्राप्तः अस्ति परन्तु तं बाधित्वा तस्य स्थाने उत्तम पुरुषः अनेन सूत्रेण विहितः एहि मन्ये उपपदम् अस्ति त्वं एहि त्वं मन्यसे अयम् अर्थः अस्ति एहि त्वं मन्यसे मन्यसे इत्यस्य स्थाने परिहासे गम्यमाने सति अत्र श्यन विकरण मन धातोः उत्तम पुरुषः कृतः किंच तस्य एकवद भावोपि विधीयते अर्थात नित्यम एकवचनम एव भवति द्विवचने प्राप्तेपि द्विवचनम न भवति बहुवचने प्राप्तेपि बहुवचनम न भवति एकवचनम एव भवति यथा एहि मन्ये तथैव एतं मन्ये एत मन्ये एतं युवां मन्येथे इति प्राप्ते तस्य स्थाने एतं मन्ये अयं प्रयोगो भवति एत यूयं मन्यद्वे इति प्रयोगे प्राप्ते एत मन्ये इति प्रयोगो भवति द्वितीयेन वाक्येन चन विकरण मन धातोः मध्यमस्य स्थाने उत्तम संज्ञकः एव आदेशो भवति असोपि एक वचनम एव भवति मन धातुः चन विकरणः आत्मनेपदी वर्तते अतः आत्मनेपदे उत्तम पुरुषैक वचने लटः स्थाने इट आदेशो भवति तस्मिन् इति प्रत्यये रूपं वर्तते मन्ये हि मन्ये एतं मन्ये एत मन्ये अग्रे ओदनं भोक्ष्यसे अयं प्रयोगः अहम् ओदनं भोक्ष्ये इत्यस्मिन् अर्थे एहि त्वं मन्यसे अहम् ओदनं भोक्ष्ये यथा एहि त्वं मन्यसे इत्यस्य स्थाने प्रयोगः संजातः एहि मन्ये तथैव त्वं अहं भोक्ष्ये इत्यस्य स्थाने प्रयोगो जातः भोक्ष्यसे अत्र मध्यम पुरुषः मन्य धातुः उपपदं यस्य सः धातुः प्रकृतिभूतः कः भुज धातुः तस्मात् भुज धातोः परिहासे गम्यमाने मध्यम पुरुषस्य स्थाने उत्तम पुरुषस्य स्थाने मध्यम पुरुषः आदेशो भवति भोक्ष्यसे अहं भोक्ष्ये इत्यस्य स्थाने भोक्ष्यसे एवं आवां भोक्ष्यावहे इत्यस्य स्थाने भोक्ष्येथे वयं भोक्ष्यामहे इत्यस्य स्थाने भोक्ष्यद्वे इति प्रयोगो भवति प्रथमेन वाक्येन मध्यम पुरुषः आदेशो भवति अयम् आदेशः त्रिषु वचनेषु भवति एवं च एकं वाक्यम् अस्ति एहि मन्ये ओदनं भोक्ष्यसे इति भुक्तः सः अतिथिभिः द्वितीयं वाक्यम् अस्ति एतं मन्ये ओदनं भोक्ष्येथे इति भुक्तः सः अतिथिभिः तृतीयं वाक्यम् अस्ति एत मन्ये ओदनं
भोक्ष्यद्वे इति भुक्तः सः अतिथिभिः। एतादृशाः प्रयोगाः परिहासे एव भवन्ति। यदि परिहासो नास्ति, तत्वकथनम् अस्ति, वस्तुकथनम् अस्ति, सत्यभाषणम् अस्ति, तर्हि एतादृशाः प्रयोगाः न भवन्ति। तदा तु यादृशः प्रयोगः प्राप्तः तादृशः एव भवति। एहि त्वं मन्यसे अहम् ओदनं भोक्ष्ये, किन्तु दुःखं गृहे ओदनः नास्ति। समाप्तः संजातः यदि वस्तुकथनम् अस्ति। एवमेव द्विवचने बहुवचने अपि एतं युवां मन्येथे आवां भोक्ष्यावहे, किन्तु ओदनः नास्ति। एत मन्यद्वे वयं भोक्ष्यामहे, स भुक्तः अतिथिभिः ओदनः। एवं वस्तुकथने प्रयोगः। तर्हि मन्ये इदानीम् अस्य सूत्रस्य अर्थः उदाहरणद्वारा स्पष्टतया अवगतः स्यात्। वाक्यद्वयम् अस्मिन् सूत्रे प्रथमस्य वाक्यस्य अर्थः मन्य धातुः पदं यस्य धातोः तस्मिन् प्रकृतिभूते धातौ तस्मात् विहितस्य लस्य स्थाने मध्यमः स्यात् उत्तमं बाधित्वा। अस्मद्युत्तमः इति सूत्रेण प्राप्तम् उत्तम पुरुषं बाधित्वा अनेन सूत्रेण मध्यमः आदेशो भवति परिहासे गम्यमाने सति। मन्यतेस्तु उत्तमः स्यात् मध्यम पुरुषं बाधित्वा। मन्य धातोः विहितस्य लस्य स्थाने प्राप्तं मध्यम पुरुषं पूर्वसूत्रेण प्राप्तं मध्यम पुरुषं बाधित्वा अनेन सूत्रेण उत्तमः भवति। उदाहरणानि अपि प्रदत्तानि। स च एकार्थस्य वाचकः एकवच्च इत्यस्य अर्थः स च एकार्थस्य वाचकः। सः यः विहितः उत्तम पुरुषः मन धातोः सः एकार्थस्यैव वाचकः, अर्थात् एकवचने एव प्रयुक्तो भवति, एकवचन संज्ञकः एव आदेशो भवति। यदि धातुः आत्मनेपदी तदा उत्तम पुरुषैकवचनः इट् भवति। यदि धातुः कुत्रचित् परस्मैपदी स्यात् तत्र उत्तम पुरुषैकवचनः मीप आदेशो भवति। द्विवचनं न भवति, बहुवचनं न भवति मन धातुः। मन धातु शेन विकरणस्तु नित्यम् आत्मनेपदी एव वर्तते। तत्र अन्यश धातुः तु प्रसंगः एव नास्ति। अतः आत्मनेपदे उत्तम पुरुषैकवचने एकः इट् एव आदेशो भवति, बहिर्वा महिं वा आदेशो न भवति। एतदनन्तरं सूत्रं वर्तते अस्मद्युत्तमः। संधि विच्छेदो विधेयः अस्मदि उत्तमः। अस्मदि इति सप्तम्येकवचनान्तम्, उत्तमः इति प्रथमैकवचनान्तम्। अत्र सूत्रे युष्मद्युपपदे समानाधिकरणे स्थानिन्यपि मध्यमः इत्यस्मात् सूत्रात् प्रथमं पदं युष्मदि इति त्यक्त्वा अंतिमं च पदं मध्यमः इति त्यक्त्वा अन्यानि पदानि अनुवर्तन्ते। उपपदे समानाधिकरणे स्थानीनि अपि एतानि पदानि अनुवर्तन्ते। अतः युष्मद्युपपदे इति सूत्रवत् अस्यापि सूत्रस्य अर्थो भविष्यति। कः अर्थः भविष्यति? तिङ्वाच्यकारकवाचिनि अस्मदि अप्रयुज्यमाने प्रयुज्यमाने च उत्तमः स्यात्। तत्र सूत्रे युष्मदि वर्तते, अत्र सूत्रे अस्मदि वर्तते। तत्र सूत्रे मध्यमः वर्तते, अत्र सूत्रे तस्य स्थाने उत्तमः वर्तते। अन्यः अर्थः समानः अस्ति। अतएव उक्तं तथा भूते। तथा भूते इत्यस्य तात्पर्यं वर्तते तिङ् वाच्य कारक वाचिनि अस्मदि प्रयुज्यमाने
अप्रयुज्यमाने च धातुर्विहितस्य लस्य स्थाने उत्तमः अर्थात उत्तम पुरुष संज्ञकः आदेशो भवति। युष्मद् शब्द प्रयोगे मध्यम पुरुषः, अश्मद् शब्द प्रयोगे उत्तम पुरुषः भवति लकारस्य स्थाने। अग्रिमं सूत्रं वर्तते शेषे प्रथमः। अत्रापि तथैव युष्मद्युपपदे समानाधिकरणे स्थानिन्यपि मध्यमः इति सूत्रात् आदिपदम् अन्त्यपदं च वर्जयित्वा अन्यानि पदानि अनुवर्तन्ते। अतः अस्यापि सूत्रस्य अर्थः तथैव भविष्यति। किं भविष्यति? तिङ्वाच्य कारकवाचिनि शेषे अर्थात युष्मदश्मद् भिन्ने उक्तात् अन्यः शेषः। युष्मद् शब्द प्रयोगः उक्तः, अश्मद् शब्द प्रयोगः उक्तः। ताभ्यां युष्मदश्मद्भ्यां भिन्नः यः शब्दः स शेष पदार्थः। शेषे युष्मदश्मद् भिन्ने तिङ्वाच्य कारक वाचिनि युष्मदश्मद् भिन्न शब्दे प्रयुज्यमाने अप्रयुज्यमाने वा प्रथमः स्यात्। धातुर्विहितस्य लस्य स्थाने प्रथम पुरुष संज्ञकः आदेशो भवति इत्यर्थः संजातः अस्य सूत्रस्य। अतएव उक्तं मध्यमोत्तमयोः अविषये शेषे इत्यस्य अर्थः। युष्मद् शब्द प्रयोगे मध्यमः भवति, अश्मद् शब्द प्रयोगे उत्तमः भवति। ताभ्यां भिन्नः अर्थात युष्मदः अविषयः अश्मदश्च अविषयः। कः? युष्मदश्मद्भ्यां भिन्नः शब्दः देवदत्तादिः। युष्मदं विहाय अस्मदं च विहाय यावन्तोऽपि शब्दाः कर्तरि लकारे कर्तृवाचकतया उपस्थिताः तेषां सर्वेषां शब्दानां प्रयोगे किं भवति? प्रथम पुरुषः भवति। मध्यम पुरुषः एकस्यैव युष्मदः प्रयोगे भवति, भवच्छब्द योगेपि न भवति। भवच्छब्द योगेपि प्रथम पुरुष एव भवति। एवं केवलम् एकस्य अस्मदः प्रयोगे उत्तम पुरुषः भवति। अन्येषां सर्वेषां शब्दानां तिङ्वाच्य कारक वाचकानां प्रयोगे प्रथम पुरुषः भवति। इदं ध्यातव्यं यत् तिङ्वाच्य कारक वाची स शब्दः स्यात्। यस्मिन् अर्थे तिङ् अस्ति तस्यैव अर्थस्य बोधकः स्यात्। त्वां पश्यति अस्मिन् वाक्ये युष्मत् शब्द प्रयोगो वर्तते। त्वां युष्मदः द्वितीय एकवचने रूपं त्वां पश्यति, किन्तु अत्र पश्यति इत्यत्र दृशधातोः लकारस्य स्थाने मध्यम पुरुषः आदेशः नास्ति। कुतो नास्ति? इदानीं भवन्तः वक्तुम् अर्हन्ति त्वां पश्यति इत्यत्र वाक्ये युष्मत् शब्द प्रयोगे सत्यपि पश्यति इत्यत्र धातुर्विहितस्य लस्य स्थाने मध्यम संज्ञकः आदेशः कुतो नास्ति? वदन्तु। इदानीं भवतां कथनस्य अवसरः, भवन्तः वदन्तु। मदीयः प्रश्नः अस्ति, भवद्भिः अयं प्रश्नः उत्तरणीयः। युष्मत् शब्द प्रयोगे यदि मध्यम पुरुषः भवति तर्हि त्वां पश्यति इत्यत्र कथं न भवति मध्यम पुरुषः? तुभ्यं ददाति इत्यत्र कथं न भवति मध्यम पुरुषः? तुभ्यं युष्मदः चतुर्थी एकवचने रूपं तुभ्यं, तुभ्यं ददाति इत्यत्र मध्यम पुरुषः कस्मात् कारणात् न भवति? अत्र
युष्मदिति पदं कर्तृवाचकं नास्ति, अतः मध्यमपुरुषो न जातः। तिङ् वाच्य कारक वाचकत्वं युष्मदि नास्ति। त्वां पश्यति इत्यत्र लकारः कर्तरि अर्थे विहितः अस्ति। कर्तरि लकारे एव पश्यति इति रूपं भवति, न तु कर्मणि लकारे। यदि कर्मणि लकारः स्यात् दृश् धातोः तदा दृश्यते इति रूपं स्यात्। पश्यति इत्यत्र लकारः कर्तरि अर्थे अस्ति, अतः लकारस्य आदेशः यः तिङ् तद् वाच्यं कारकं कर्तृकारकं तस्य कर्तृकारकस्य वाचकः युष्मत् शब्दः अत्र नास्ति। यतोहि त्वाम् इत्यत्र कर्मणि द्वितीया वर्तते। युष्मत् शब्दः कर्मपरः, कर्म विशेष बोधकः, तिङ् तु कर्तृवाचकः, अतः उभयोः समानाधिकरण्यं नास्ति। तिङा सह युष्मदः समानाधिकरण्ये सति मध्यम पुरुषो भवति। यथा त्वं पठसि अत्र अस्ति समानाधिकरण्यम् उभयोः, कयोः? तिङः युष्मदश्च। पठसि इत्यत्र यः तिङ् सकर्तृवाचकः, युष्मद् शब्दः अपि कर्तृवाचकः, अतः उभयोः समानाधिकरण्यम् एकार्थबोधकत्वम् अस्ति। अतः त्वं पठसि इति प्रयोगो भवति, लस्य स्थाने मध्यम पुरुषः भवति। परन्तु त्वां पश्यति इत्यत्र यः तिङ् स तु कर्तृवाचकः, त्वाम् इत्यत्र यः युष्मद् शब्दः स तु कर्मबोधकः। अतः तयोः युष्मद् शब्द तिङ् प्रत्यय अनयोः समानाधिकरण्यम् एकार्थबोधकत्वं नास्ति। एकः कर्तृवाचकः, द्वितीयः कर्मवाचकः। अतः युष्मद् शब्द प्रयोगे सत्यपि अत्र लकारस्य स्थाने मध्यम पुरुषो न भवति। एवमेव तुभ्यं ददाति इत्यत्र अत्र युष्मद् शब्दः संप्रदान बोधकः, तिङ् कर्तृबोधकः, तयोः समानाधिकरण्यं नास्ति, अतः मध्यम पुरुषो न भवति। एवमेव उत्तम पुरुष विषयेपि प्रथम पुरुष विषयेपि ज्ञातव्यम्। यदा तिङा सह युष्मद् शब्दस्य समानाधिकरण्यम् एकार्थबोधकत्वं तदा मध्यम पुरुषः। यदा तिङा सह अस्मद् शब्दस्य एकार्थबोधकत्वं तदा उत्तम पुरुषः। यदा तिङा सह युष्मदस्मद् भिन्न शब्दस्य एकार्थबोधकत्वं तदा प्रथम पुरुषो भवति। इदानीं पुरुष व्यवस्था पूर्णतया बोधिता, भवद्भिः अवगतः स्यात्। पुरुष व्यवस्थायां संजातायाम् अग्रे वचन व्यवस्था तो पूर्वतः उक्ता एव। सुबन्त प्रकरणे एव वचन व्यवस्था उक्ता। एक वचनादि संज्ञाः तु अत्र विहिता। तान्येक वचन द्विवचन बहुवचनान्येकशः इति सूत्रेण लब्ध प्रथमादि संज्ञानां त्रिकाणाम् एकैकशः एक वचन द्विवचन बहुवचन संज्ञा कृता। यथा प्रथम पुरुषे परस्मैपदे टिपः एक वचन संज्ञा, तसः द्विवचन संज्ञा, जेः बहुवचन संज्ञा, एवं सिप एक वचनम, थस द्विवचनम, थ बहुवचनम, निप एक वचनम, वस द्विवचनम, मस बहुवचनम, एवं आत्मने पदे त एक वचनम, त आताम द्विवचनम, झ बहुवचनम, थास एक वचनम, आताम द्विवचनम, ध्वम बहुवचनम, इट एक वचनम, बहि द्विवचनम, महिं एक वचनम। वचन संज्ञा कृता बहुवचन, महिं बहुवचन। यदा एकत्व विवक्षा भवति तदा एक वचनम भवति। एकत्व विवक्षा कस्मिन्? यदा कर्तरि लकारः आगतः तदा कर्तरि एकत्व विवक्षा यदि भवेत् तदा लकारस्य स्थाने
एक वचन संज्ञकः आदेशो भविष्यति। युष्मदस्मद् भिन्ने शब्दे कर्तरि तत् कर्तृगतैकत्व विवक्षायां लकारस्य स्थाने परस्मैपदे प्रथम पुरुषैक वचने तिवादेशो भविष्यति। सः भवति भवति इत्यत्र तिङ् तद् शब्दः उभौ समानार्थकौ द्वयोः एकः अर्थः कर्ता। अतः तद् शब्द प्रयोगे प्रथम पुरुषः। सः इत्यत्र एकवचनम् अस्ति, अर्थात कर्तृगता एकत्व संख्या विवक्षिता वर्तते। तस्मात् लकारस्य स्थाने प्रथम पुरुषस्य एकवचनं तिप् आदेशो भवति, सः भवति। एवमेव तौ भवतः अत्र तद् शब्दस्य तिङः सामानाधिकरण्यात् प्रथम पुरुषः अस्ति। तौ इत्यत्र द्वित्व विवक्षा वर्तते द्विवचनेन, अतः द्वित्व विवक्षायां लकारस्य स्थाने अपि द्विवचन संज्ञकः तस् आदेशो भवति। एवं ते भवन्ति तद् शब्दस्य तिङः सामानाधिकरण्यम् अस्ति, एकार्थबोधकत्वं कर्तृरूपैकार्थबोधकत्वम् अस्ति, अतः प्रथम पुरुषः भवति। तत्रापि कर्तरि बहुत्व विवक्षा अस्ति, अतः लस्य स्थाने प्रथम पुरुषस्य बहुवचनं झि आदेशो भवति, ते भवन्ति। एवमेव मध्यम पुरुषे कर्तृगतैकत्व विवक्षायाम् एकवचनं सिप् आदेशः परस्मैपदे, कर्तृगत द्वित्व विवक्षायां द्विवचने थस् आदेशः, कर्तृगत बहुत्व विवक्षायां बहुवचनं थ आदेशो भवति। एवमेव उत्तम पुरुषे कर्तृगतैकत्व विवक्षायां मेप्, कर्तृगत द्वित्व विवक्षायां बस्, कर्तृगत बहुत्व विवक्षायां मस् आदेशो भवति। एवमेव आत्मनेपदे अपि प्रथम पुरुषे कर्तृगतैकत्व विवक्षायां त, प्रथम पुरुषे कर्तृगत द्वित्व विवक्षायां आतां, कर्तृगत बहुत्व विवक्षायां झ। एवं मध्यम पुरुषे कर्तृगतैकत्व विवक्षायां थास्, कर्तृगत द्वित्व विवक्षायां आथां, कर्तृगत बहुत्व विवक्षायां ध्वम्। एवं उत्तम पुरुषे कर्तृगतैकत्व विवक्षायां इट्, कर्तृगत द्वित्व विवक्षायां बहि, कर्तृगत बहुत्व विवक्षायां हिन्, एते आदेशाः भवन्ति। इदानीं कदा लस्य स्थाने अष्टादशसु प्रत्ययेषु कः प्रत्ययः आदेशो भविष्यति इति व्यवस्था संपूर्णतया विहिता। इदानीम् अग्रे धातूनां लकारेषु आदेशाः वक्ष्यन्ते। सर्वप्रथमः धातु पाठे भू धातुः पठितः। स च धातुः सत्तायाम् अर्थे वर्तते। भूसत्तायां प्रथमः धातुः भूसत्तायाम्। अर्थनिर्देशः यद्यपि आधुनिकः भगवता पाणिनिना धातूनाम् एव पाठः कृतः वर्तते। धातुपाठे अर्थविरहितानाम् एव पश्चात् कालिकैः आचार्यैः तेषां धातूनां ते अर्थाः विनिर्दिष्टाः सन्ति। अत्र आचार्यैः नागोजी भट्ट महोदयैः वयं बोधिताः यत् प्रथमतया भूधातोरेव निर्देशः विशिष्ट प्रयोजनकः, किंच अर्थनिर्देशेपि
सत्ता रूपार्थ निर्देशोपि विशिष्ट प्रयोजनकः। किं तद् विशिष्ट प्रयोजनम्? तर्हि वक्तुक्तं मंगलम्। यथा भगवता पाणिनिना मंगलार्थं वृद्धि शब्दः ग्रन्थस्य आदौ प्रयुक्तः वृद्धिरादैच इत्यत्र, यथा उक्तं भगवता भाष्यकारेण मंगलार्थं वृद्धि शब्दम् आदितः प्रयुङ्क्ते। मंगलादीनि मंगल मध्यानि मंगलान्तानि च शास्त्राणि प्रथन्ते इत्यादिभिर्वाक्यैः। यदा सूत्राणाम् आदिभूतः शब्दः वृद्धि शब्दः, तथैव धातूनाम् आदिभूतो धातुः भू धातुः वर्तते। अयम् अपि मंगलार्थः। यतो हि मंगलार्थाः तिस्रः व्याहृतयः सन्ति प्रसिद्धाः। भवन्तः जानन्ति एव, भूः, भुवः, स्वः। आसु तिस्रेषु व्याहृतिषु प्रथमा व्याहृतिः भूः, तस्यैव संसूचकः अयं भूधातुः। मंगलभूत व्याहृति स्मारकतया अयं भूधातुः सर्वेषां धातूनाम् आदौ प्रयुक्तः धातुपाठस्य मंगलार्थो भवति। एवमेव अस्य अर्थः कः? सत्ता। अयम् अर्थोपि मंगलार्थः। कथं? सत्ता अनेन सत्यस्य वस्तुनः, परमार्थ सत्यस्य वस्तुनः कस्य? परब्रह्मणः निर्देशो विहितः। पारमार्थिकी सत्ता परब्रह्मणः एव अस्ति। परमार्थ सत् वस्तु एकम एव वर्तते। तत् किं? परं ब्रह्म। तदेव सौम्येदमग्रहासीत्। तस्यैव सत्ता अस्ति। तद्भिन्नानां सर्वेषां प्रपञ्चानां सर्वेषां पदार्थानां सर्वस्य वस्तुनः या सत्ता, सा तस्य परमात्मनः सत्ताम् आदायैव व्यावहारिकी सत्ता वर्तते, पारमार्थिकी न। परमार्थ सद वस्तु तदेव भवति यद अग्रेपि आसीत्, इदानीम् अपि अस्ति और प्रलयेपि भविष्यति। तस्य सत्ता पारमार्थिकी सत्ता भवति। यद अग्रे नासीत् अन्तेपि न भविष्यति, इदानीं दृश्यमाना अस्ति यस्य वस्तुनः सत्ता, सा सत्ता व्यावहारिकी सत्ता वर्तते। यावद् व्यवहारं तस्य सत्ता अस्ति। सत्ता शब्देन यस्य पारमार्थिकी सत्ता तस्य वस्तुनः परब्रह्मणः निर्देशः संजातः विभुर्विजयतेतराम् इति स्मारितः। अतः भूधातुरपि अतस्य अर्थ निर्देशोपि सत्तारूपार्थ निर्देशोपि उभौ मांगलिकौ। येन सर्वेषाम् अध्येतॄणाम् अध्यापकानां च मंगलं स्यात्, शास्त्रस्य च सर्वकालिकः सार्वदेशिकः प्रचारः स्यात्, प्रसारः स्यात्। तदर्थम् आदौ भूसत्तायाम् इति निर्देशः कृतः। अतः प्रथमो धातुः भूधातुः। भूधातुः आदिः यस्य स भुवादिः। भुवादेः प्रकरणं भुवादि प्रकरणम्। अतः तिङन्तेषु सर्वप्रथमं भुवादि प्रकरणं वर्तते। यतो हि अस्य प्रकरणस्य आदिभूत धातुः भूधातुः वर्तते।
भूसत्तायाम् इत्यस्मात् धातोः सत्तायाम् अर्थे वर्तमानात् भूधातोः कर्तरि अर्थे लट् लकारो विधीयते। लकाराः त्रिषु अर्थेषु भवन्ति। लः कर्मणि चाकर्मकेभ्यः इति सूत्रेण लकाराः सकर्मकेभ्यो धातुभ्यः कर्तरि कर्मणि च भवन्ति, अकर्मकेभ्यो धातुभ्यश्च भावे कर्तरि भावे च भवन्ति। कर्तरि सर्वेभ्यो धातुभ्यो भवन्ति, कर्मणि केवलं सकर्मकेभ्यो धातुभ्यो भवन्ति, भावे च केवलम् अकर्मकेभ्यो धातुभ्यो भवन्ति। अत्र प्रथमं कर्तरि एव लकाराः विधीयन्ते। कर्तृलकाराणाम् एव रूपाणि व्युत्पाद्यन्ते। कर्मणि भावे च लकारे सति यानि रूपाणि भवन्ति तानि रूपाणि अग्रे भाव कर्म प्रक्रियायां प्रदर्शयिष्यन्ते। भाव कर्म प्रक्रिया अग्रे आयास्यति। प्रथमं दशगणाः सन्ति, भ्वादिगणम् आरभ्य चुरादिगणपर्यन्तं दशगणाः सन्ति। तेषां प्रकरणानि सन्ति, भ्वादिप्रकरणम्, अदादिप्रकरणम्, ज्योत्यादिप्रकरणम् इत्यादीनि। तदनन्तरं ण्यन्तप्रकरणं वर्तते, सन्नन्तप्रकरणं वर्तते, यङन्तप्रकरणं, यङ्लुगन्तप्रकरणं वर्तते। एतेषां प्रकरणानाम् अनन्तरं नाम धातु प्रक्रिया, कण्ड्वादि प्रकरणं, आत्मनेपद प्रकरणं, परस्मैपद प्रकरणम्, एतानि प्रकरणानि सन्ति। एतेभ्यः अनन्तरं भाव कर्म प्रक्रिया। यदा कर्तरि सर्वविधानां लकाराणां सर्वविधानां प्रत्ययानां सर्वगणपठितानां सन्नन्तानां यनन्तानां यङ्लुगन्तानां ण्यन्तानां सर्वेषां धातूनां यदा सर्वे लकाराः प्रदर्शयिष्यन्ते तदनन्तरं तेषां लकाराणां प्रदर्शनानन्तरं भाव कर्म प्रक्रिया अर्थात भावे कर्मणि च लकारे सति धातूनां कीदृशानि रूपाणि भवन्ति इति भाव कर्म प्रक्रियायां प्रदर्शयिष्यते। सा प्रक्रिया तत्प्रकरणम् अति लघु एव वर्तते। कर्तरि लकारे एव रूपाणां बाहुल्यं दृश्यते। अतः सर्वेषु तेषु प्रकरणेषु कर्तृलकाराः प्रदर्श्यन्ते। भवति इत्यादि पदसिद्धिः श्वः अस्माभिः प्रदर्शयिष्यते। इदानीं तु भूसत्तायाम् इत्येतावत् पर्यन्तं व्याख्यानं सञ्जातम्। ओम शान्ति शान्ति शान्ति।